झालेलो डांगर बंदीन चरण डोळ्याने पाहिन रूप तुझे प्रेमे अलिंगिन आनंद पूजिन भावे वारिन म्हणे नाम त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविण त्वमेव त्वमेव सर्वं मम देव देव कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणाय समर्पयामि। अच्युतं केशवं राम नारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे। श्री गुरुदेव दत्त। हरि ओम। यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् देहनागं महिमानसजन्त यत्र पूर्वी साध्या सन्ति देवाः। ॐ राजाधिराजाय प्रसय्य सायिने नमो वयं वैश्रवणाय कुर्महे। समे कामान् कामकामाय मह्यं कामेश्वरो वैश्रवणो दधातु। कुबेराय वैश्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोज्यं स्वाराज्यं वैराज्यं पारमेष्ठ्यं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्यात् ईशात् सार्वभौमः सार्वा युषान्तार्धा परार्धात् पृथिवी समुद्रपर्यन्ताया एकनार्दितपेश श्लोको विगीतो मरुतः परिवेष्टारो मरुतस्यावसङ्गृहे आवीक्षितस्य कामप्रियैर्विश्वे देवा सभासदैति। श्रीनारायण वासुदेवा सच्चिदानंद सद्गुरु साईनाथ महाराज की जय।